सदा विमुक्तसाधकाम् कलाधरावतंसकम् विलासिलोकरञ्जकाम् अनायकेकनायकम् विनाशिदैत्यदैत्यकाम् नतासुवासुनाशकम् नमामि तम् विनायकम् न तेतिरातविकरम् नवोदितार्गभास्वराम् नमः सुरारिनिर्जनम् नतादिपाग उद्भरम् स्वरेश्वरम् निधीश्वरम् गजेश्वरम् गणेश्वरम् महेश्वरम् तमश्रिये परात्परम् निरन्तरम् समस्तलोकशङ्करम् निरस्तदैत्यकुञ्जराम् धरेतरोदरम् वरम् वरे भवक्त्रमक्षराम् कृपाकरम् क्षमाकरम् मुदाकरम् यशस्कराम् नमस्करम् नमस्कृताम् नमस्करोमि भास्वराम् अकिञ्चनार्तिमार्जनम् चिरक्तिलोक्तिभाजनाम् पुरारिपूर्वनन्दनम् सुरारिगर्वचर्वणाम् प्रपञ्चनाशभीषणम् धनञ्जयादिभूषणाम् कपोलदानवारणम् भजे पुराणवारणाम् नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजाम् चिन्तरोपमन्तहीनि मन्तराय क्रन्दनाम् हृदयन्तरे निरन्तरम् वसन्तमेव योगिनाम् तमेकदन्तमेव तम् विचिन्तयामि सन्तताम् महागणेश पञ्चरत्नमादरेण योन्महाम् प्रगायति प्रभासके हृदि स्मराम् गणेश्वराम् अरोगतामदोषताम् सुसाहितीम् स्वपुत्रताम् समाहितायुरष्टभूतमभ्युपेति सोचिरान् मुदाकराद्रमोदकम् सदा विमुक्तिसाधिकम् कलाधरावतंसकम् विलासिलोकरञ्जकम्